ओम श्री गुरुभ्यो नमः हरि ओम आगमार्थं देवानांगमनार्थं रक्षतां कुरुघण्टारवन्नितं देवताह्वानलाञ्छनं एष रक्षोहर श्रीमान् सर्वासगनासनः अनेन घण्टाभ्यर्थवादयेत्तां मनोहरं देहो देवालयः प्रोक्तो देवो देवस्वासुरः यजेर्ज्ञाननिर्माल्यं सोमं भावेन पूजयेत् उत्तप्तोज्जलकान्तनेन रजनं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकविद्यकाविदस्तम्भैश्च द्वारैश्चावरतनाय खचिते शोभाभिः मण्डलेः तत्रान्येरविचित्रसङ्गतवने प्रोद्भासते स्वस्तिः मुक्ताजालविलम्ब्रमण्डपयुधेश्च नानारत्नविलम्बदेश्चकलधीरत्तन्दकोभावकं माणिक्योज्ज्वलदीपदे प्रसदे लक्ष्मीविलासात्परं ध्यायेन्मण्डपमर्तनेषु कलशे एवं सारकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओम पूर्वद्वारे द्वारश्री महाधात्रे महाविधात्रे नमः दक्षिणद्वारे द्वारश्री महाचंदाय महाप्रतंदाय नमः पश्चिमद्वारे द्वारश्री महादजाय महाविजयाय नमः उत्तरद्वारे द्वारश्री महाशंखनिधये महापुष्पनिधये नमः द्वारपालकपूजां समर्पयामि। ओम ह्रीं परमात्माद्यशेषगुरुपादं विजक्रमेण स्वगुरुपादां गम्यावत्तावत्तनोमि आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कुर्मोदेवता आधारशक्तिकमलासनाय नमः प्रत्युद्वयाधृता लोकादिवित्वमुष्टुनाधृता पञ्चधारयमान् देवी पवित्रं गुरुरासनं कूर्मासनाय नमः अपसर्पन्वते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन शंध्रुवादिना तीक्ष्णदपष्ट्रमहाकाया कल्पान्तधानोपमा भैरवाय नमस्तुभ्यमभिज्ञानं धातुमर्हसि अपक्रान्तभूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे ॐ क्षं ब्रं लं यं हस्त्राय फट् ओम गुरुभ्यो नमः गंगणपते महतं दुर्गायै महाक्षं क्षेत्रमालाय महतं सरस्वती परमात्मने नमः प्रणवस्य परब्रह्म ऋषिः दैवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः ओम भूः ओम भवः ओम सुवः महापञ्चमन्तपः ओम सत्यम् ओम आपो ज्योतिर्भवस्वरोम् ओं नमो नारायणाय गंगाद्या सर्वतीर्था संहिता सन्तु श्री गंगे श्री भागीरथी तच्छंयोरावणी भयगातुं विज्ञाय गातुं विज्ञपतये दैवी स्वस्तिरस्मः स्वस्तिर्माभेभ्यः ऊर्ध्वञ्जिघातुभयशतं षण्णोऽस्तुत्पदे एषं चतुष्पदे ओं शान्तिः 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 आत्मशरीरशुद्धिरस्तु गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले सन्निधिं कुरु कलशदेवताभ्यो ध्यान आवाहनादि षोडशोपचारपूजा समर्पयामि। आत्मने नमः अन्तरात्मपरमात्मने नमः गन्धपुष्पाक्षरधूपदीपनैवेद्य नमस्कारादि सर्वोपचारपूजा समर्पयामि। स्वदक्षिणदिग्भागे भूमौ चतुस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खन्निधाय ॐ ॐ ॐ इति प्रणवेन नमापूर्य शङ्खाय नमः चक्राय नमः क्षं ऋषि भव ठम् अमृती भव शङ्खं चन्द्रार्कदैवतं मध्ये प्रणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुग्महे पद्मगर्भाय धीमहि तन्नः शङ्खप्रचोदयात् पाञ्चजन्यायुग्महे पद्मगर्भाय धीमहि तन्नः शङ्खप्रचोदयात् पाञ्चजन्यायुग्महे पद्मगर्भाय धीमहि तन्नः शङ्खप्रचोदयात् त्रैलोक्यां यानि तीर्थानि वासुदेवस्य राज्ञया शङ्खे तिष्ठन्ति राजेन्द्रः तस्मात् शङ्खं प्रपूजयेत् त्वं पुरा सागरोत्पन्नविष्णुना वेदतक्रे गर्भादेवानि नारीणां विशीर्यन्ते सहस्रदा तव नादेन पाताले पाञ्चजन्यनमोऽस्तुते विलय्यान्ति पापानि हिमवद्भास्करो रजे दर्शनादेवशङ्खस्य किं पुरस्परसरेतु हत्वा गृहङ्गरे कृत्वा त्रैर्यवैष्णवी स्नाविधि गोविन्दं तस्य पुण्यपरन्तकं शङ्खतीर्थं कलशोदके निक्षिप्य देवस्य मूर्तिस्त्रिः प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यसिन्दोजं भ्रावितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुतं दहेत्। ॐ करिष्यमाणकर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। हस्ते दूर्वाक्षरान् गृहीत्वा गणपतिं ध्यायेत् गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठदानं ब्रह्मणां ब्रह्मणस्पद आनश्वन्मन्वदिविश्रीधातरम् ॐ भूः गणपतिमावाह्यामि ॐ भुवः गणपतिमावाह्यामि ॐ सुवः गणपतिमावाह्यामि ॐ भूर्भुवस्वः श्रीमन्महागणपतिम् आवाह्यामि। महागणपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादार्घ्योः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयमाचमनीयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धान् समर्पयामि अक्षतान् समर्पयामि पुष्पाणि समर्पयामि मम पूजां करिष्ये।
ओम सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लंबोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः भालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनामपूजां समर्पयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाघ्रापयामि धूरसिधूर्वधूर्वन्तं तन्धोर्वयम् अयं धूर्वामः धूपमाघ्रापयामि ॐ वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि सात्यन्द्रवत्संयुक्तं वन्दिनायोजितं मया दीपं ग्रहाणदेवेशा त्रैलोक्यविनावः दीपं दर्शयामि निवेद्यार्थे ॐ विश्वामित्रऋषिः गायत्रीच्छन्दस्सविता देवता तत्सवितृवरेण्यं भृगो देवश्रीमिः धियो योः प्रचोदयात् अमृते भव सत्यं वर्तेरपरिषञ्चामि महागणपतये नमः नैवेद्यार्थे इदं कदलीफलन्दभानैवेद्यं निवेदयामि ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया प्रगृह्यतां मध्ये मध्ये अमृतपानीं समर्पयामि समर्पित कदलीफलन्दभानैवेद्यं विसर्जयामि तृप्तिरस्तु नीराजनविनियोगः नीराजनार्थे पुष्पाक्षतां समर्पयामि सकलाराधनैस्वर्चितमस्तु ॐ क्षेत्रस्याधिपतिं प्रार्थयेत् ॐ क्षेत्रस्य पतिनामजगं हिते देवतिनामसि कामश्वम्भोषजित्वासनो प्रणादीर्षे क्षेत्रमानाय नमः ॐ वास्तो अष्पदे प्रजानि ह्यस्मान् स्वावेशो अनमेवो भवानः यत्त्वेमहे प्रतिदन्दो जोस्व छन्द एतद्पदे सञ्जोस्पदे वास्तोष्पदये नमः गणपतिक्षेत्रपाल वास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि ॐ भद्रं कर्णे विश्रुणुयामदेवाः भद्रं पश्येमाक्षभिर्जलत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराजीकरन्ताय विघ्ननाशने शिवसुराय श्रीवरवरदमूर्तये नमः ॐ सुमुखश्चैकदन्तश्चाकपिलो गजकर्णकः लम्बोदर्ष्टविकटो विघ्नादो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पानतन्द्रोगजाननः द्वादशैतानि नामानि यः पठेषु ज्ञानपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य निराजते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तये ओम स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहर्षकवर्षे बौद्धावतारे अस्मिन् वर्तमाने नव्यावहारिके प्रभवादिषष्ठिसंवत्सराणां मध्ये क्रोधिनाम संवत्सरस्य उत्तरायणे वसन्तऋतौ वैशाखमासे कृष्णपक्षे अद्य त्रयोदश्यायां तिथौ वासरस्तु हिन्दुवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ ममोपात्तद्विदक्षेद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्मविशेषण इदानीन्तन मनुष्ये द्विजन्मविशेषं प्राप्तवतोः अद्यतने सेवाकर्तॄणां नामधेयस्य लोकेश नामधेयस्य भरणी नक्षत्रे मेषराशौ जातस्य पुट्टस्वामी नामधेयस्य मघानक्षत्रे सिंहनाशौ जातस्य सुनील नामधेयस्य विशाखानक्षत्रे वृश्चिकनाशौ जातस्य आनंद नामधेयस्य कृत्तिकानक्षत्रे मेषराशौ जातस्य एमएस आनंद नामधेयस्य मूलानक्षत्रे धनुराशौ जातस्य मदन मोहन नामधेयस्य धनिष्ठानक्षत्रे कुंभराशौ जातस्य नन्दीशनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशौ जातस्य प्रकाश शिवराज नामधेयस्य
चलवादिनावधेयस्य उत्तरानक्षत्रे कन्याराशोजातस्य नव्यश्रीनाम्न्याः वृश्चिकराशोजातस्य अनुराधानक्षत्रे रविकुमारनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशोजातस्य मोहननामधेयस्य मघानक्षत्रे सिंहराशोजातस्य निरञ्जननामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य वसन्तनामधेयस्य वृषभराशोजातस्य लतापाणीनाम्न्याः मेषराशोजातस्य हेमन्तनामधेयस्य कर्काटकराशोजातस्य श्रीदासनामधेयस्य विशाखानक्षत्रे तुलाराशोजातस्य चेतननामधेयस्य हस्तानक्षत्रे कन्याराशोजातस्य सङ्गम्मानाम्न्याः कुम्भराशोजातस्य महेशनामधेयस्य मघानक्षत्रे सिंहराशोजातस्य सुमतीनाम्न्याः कुम्भराशोजातायाः समन्वितानाम्न्याः कुम्भराशोजातायाः सौभाग्यनाम्न्याः कुम्भराशोजातायाः नरेन्द्रशर्मनामधेयस्य आर्द्रानक्षत्रे मिथुनराशोजातस्य कीर्तननामधेयस्य पुनसोनक्षत्रे मिथुनराशोजातस्य लेखनानाम्न्याः भरणीनक्षत्रे वेषराशोजातायाः राघवेन्द्रनामधेयस्य हस्तानक्षत्रे कन्याराशोजातस्य दीपिका कीर्तननामधेयस्य उत्तराभाद्रानक्षत्रे मीनराशोजातायाः चिन्तननामधेयस्य रेवतीनक्षत्रे मीनराशोजातायाः विजयकुमारनामधेयस्य रोहिणीनक्षत्रे वृषभराशोजातस्य हरिकृष्णनायकनामधेयस्य पुरुषोनक्षत्रे कर्काटकराशोजातस्य अभिषेकनामधेयस्य धनिष्ठानक्षत्रे कुम्भराशोजातस्य टीकाटयनामधेयस्य रेवतीनक्षत्रे मीनराशोजातस्य श्रीनाथनामधेयस्य मूलानक्षत्रे धनुराशोजातस्य सन्तोषनामधेयस्य कुम्भराशोजातस्य चिदानन्दनामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य धनुष् हनुमान्नामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशोजातस्य नन्दमहेशनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य रमेशनामधेयस्य कुम्भराशोजातस्य जगन्नाथरेड्डिनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य भारतीभट्टनामधेयस्य धनिष्ठानक्षत्रे कुम्भराशोजातस्य वेङ्कटरमणनामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य सोमशेखरनामधेयस्य रेवतीनक्षत्रे मीनराशोजातस्य कृपास्नौडनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य श्रीनिवासनामधेयस्य उत्तराषाढानक्षत्रे धनुराशोजातस्य केशवमूर्तिनामधेयस्य पुनसोनक्षत्रे मिथुनराशोजातस्य निरञ्जननामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य चुञ्चेगौडनामधेयस्य अश्विनीनक्षत्रे मेषराशोजातस्य गङ्गानाथनामधेयस्य श्रवणानक्षत्रे मकरराशोजातस्य जगदीशनामधेयस्य उत्तराषाढानक्षत्रे मकरराशोजातस्य अनिरुद्धनामधेयस्य कृत्तिकानक्षत्रे मेषराशोजातस्य सुन्दरेशनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशोजातस्य नागरत्ननामधेयस्य धनिष्ठानक्षत्रे मकरराशोजातस्य नागराजनामधेयस्य पूर्वाषाढानक्षत्रे धनुराशोजातस्य मञ्जुनाथनामधेयस्य हस्तानक्षत्रे कन्याराशोजातस्य जयलक्ष्मीनामधेयस्य पुष्यानक्षत्रे पुनर्वसुनक्षत्रे मिथुनराशोजातस्य विष्णुवेङ्कटेशनामधेयस्य मृगशिरानक्षत्रे वृषभराशोजातस्य सुन्दरेशनामधेयस्य कुम्भराशोजातस्य दर्शननामधेयस्य उत्तराभाद्रानक्षत्रे मीनराशोजातस्य शशिधरनामधेयस्य उत्तराभाद्रानक्षत्रे मीनराशोजातस्य राघवेन्द्रनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य हर्षराघवेन्द्रनामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य श्रीशैलनामधेयस्य चित्तानक्षत्रे तुलाराशोजातस्य सचिन्नामधेयस्य श्रीनक्षत्रे मेषराशोजातस्य प्रसन्नकुमारनामधेयस्य मृगशिरानक्षत्रे वृषभराशोजातस्य महादेवनामधेयस्य सिंहराशोजातस्य सचिन्नामधेयस्य चित्तरानक्षत्रे कन्याराशोजातस्य प्रकाशमूर्तिनामधेयस्य चित्तानक्षत्रे कन्याराशोजातस्य पाण्डुरङ्ग अप्पण्णवडिगेर्नामधेयस्य शुभनक्षत्रे शुभराशोजातस्य प्रवीणकुमारनामधेयस्य उत्तराषाढानक्षत्रे सिंह मकरराशोजातस्य सुनील नागप्पनायकनामधेयस्य श्रवणानक्षत्रे मकरराशोजातस्य सावित्री शिवानन्दनामधेयस्य हस्तानक्षत्रे कन्याराशोजातस्य श्रीदेवीनाम्न्याः कृत्तिकानक्षत्रे वृषभराशोजातस्य टी.सी. उमेशनामधेयस्य उत्तराषाढानक्षत्रे मकरराशोजातस्य श्रीशा पी.एस्. पुष्यानक्षत्रे जातस्य जयन्तीनाम्न्याः मृगशिरानक्षत्रे मिथुनराशोजातस्य जयप्रकाशनामधेयस्य रोहिणीनक्षत्रे वृषभराशोजातस्य
नागराजनामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशोजातस्य आदिदेवनामधेयस्य श्रवणानक्षत्रे मकरराशोजातस्य दिनेशनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य हेमनाथकुमारनामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य कीर्तनकुमारनामधेयस्य पुनर्वसुनक्षत्रे मिथुनराशोजातस्य स्वस्तिक्षट्टिनामधेयस्य वृषनानक्षत्रे मिथुनराशोजातस्य साक्षी षट्टिनामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य गीताषट्टिनामधेयस्य धनिष्ठानक्षत्रे कुम्भराशोजातस्य शिवराजनामधेयस्य कृत्तिकानक्षत्रे कृत्तिकानक्षत्रे वृषभराशोजातस्य शिवराज शिल्पकुमारीनाम्याः श्रवणानक्षत्रे मकरराशोजातस्य हरीशनामधेयस्य कर्काटकराशोजातस्य सचिन् पूजारीनामधेयस्य अश्विनीनक्षत्रे मेषराशोजातस्य योगेशनामधेयस्य मूलानक्षत्रे धनुराशोजातस्य वेङ्कटेशनामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशोजातस्य अनिश्चितपूजारीनामधेयस्य मेषराशोजातस्य अश्विनीनक्षत्रे सुजाता पूजारीनामधेयस्य मनोसो नक्षत्रे पूर्वाषाढानक्षत्रे धनुराशोजातस्य प्रशान्तनामधेयस्य अर्धनानक्षत्रे मिथुनराशोजातस्य प्रणीत काञ्चन्नामधेयस्य अर्धनानक्षत्रे मिथुनराशोजातस्य हेमानाथनामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य शिवोनामधेयस्य श्रवणानक्षत्रे मकरराशोजातस्य पुट्टम्मानाम्याः हस्तानक्षत्रे कन्याराशोजातस्य योगेन्द्रनामधेयस्य मूलानक्षत्रे धनुराशोजातस्य यशोदानाम्याः ज्येष्ठानक्षत्रे वृश्चिकराशोजातस्य स्वातीनाम्याः विशाखानक्षत्रे तुलाराशोजातस्य विशालनामधेयस्य उत्तराफल्गुनीनक्षत्रे कन्याराशोजातस्य धनराजनामधेयस्य पूर्वाषाढानक्षत्रे धनुराशोजातस्य अनूपकुमारनामधेयस्य उत्तराभाद्रानक्षत्रे मीनराशोजातस्य श्रीधरनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य हनुमेशनामधेयस्य वृणीनक्षत्रे मेषराशोजातस्य कृषिकेशनामधेयस्य वृणीनक्षत्रे मेषराशोजातस्य महेशनामधेयस्य वृणीनक्षत्रे मेषराशोजातस्य राघवेन्द्रनामधेयस्य विजयलक्ष्मीनाम्याः अश्विनीनक्षत्रे मेषराशोजातस्य श्रीकान्तनामधेयस्य उत्तराषाढानक्षत्रे मकरराशोजातस्य रजनीनाम्याः ज्येष्ठानक्षत्रे वृश्चिकराशोजातस्य सात्विकनामधेयस्य हस्तानक्षत्रे कन्याराशोजातस्य शार्वीनाम्याः रेवतीनक्षत्रे मीनराशोजातायाः लोकेश बल्लालनामधेयस्य वृणीनक्षत्रे मेषराशोजातस्य देवेन्द्रप्पनामधेयस्य मीनराशोजातस्य मोहननामधेयस्य उपानक्षत्रे सिंहराशोजातस्य दीपिकानाम्याः मघानक्षत्रे सिंहराशोजातायाः प्रज्वल भट्टनामधेयस्य विशाखानक्षत्रे तुलाराशोजातस्य आनन्दनामधेयस्य कृत्तिकानक्षत्रे मेषराशोजातस्य चन्द्रशेखरगौडनामधेयस्य आर्द्रानक्षत्रे मिथुनराशोजातस्य ईरण्णगौडनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य हनुमन्तनामधेयस्य पुनसोनक्षत्रे कर्काटकराशोजातस्य गंगाधरनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य साईनाथसिंह रजपूतनामधेयस्य मृगशिरानक्षत्रे मिथुनराशोजातस्य रेणुकानाथ्यनामधेयस्य उत्तराभाद्रानक्षत्रे मीनराशोजातस्य श्रीशैलमळवङ्किनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य सर्वेषां सहकुटुम्बस्य इष्टकाम्यार्थफलसिद्ध्यर्थम् क्षेमस्थैर्यवीर्य अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रपुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्म प्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्मात्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेद धान्यरौप्य पुरुस्तेज शूद्रप्रेष्यत्व अन्त्यहीनसख्य सुतत्याग दारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुरभाषण क्षेत्रहरणादि आतताजित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परधारापहरण
मांसादिनिषिद्धभक्षण निमित्तानां गार्हस्थ्य पंचमहायज्ञादि अकरण निमित्तानां महापातकानां अतिपातकानां उपपातकानां समपातकानां संकलीकरणानां मलिनीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानां अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थम् महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशयफलसिद्ध्यर्थं परेः कृत क्रियमाण करिष्यमाण सकल मंत्रतंत्रयंत्रौषध विषचूर्ण प्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनित तापत्रय निवृत्त्यर्थं गृहे वसदां द्विपदां चतुष्पदां च नीरोग्यशतायुष्सिद्ध्यर्थं पुत्र पौत्र धन धान्य तेजो लक्ष्म्यादि सकल संपत् समृद्ध्यर्थं श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं क्षेत्रे कार्यश्यमाण जीर्णोद्धार कार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्री बसवेश्वरस्य पूर्णानुग्रह पूर्णप्रसारसिद्ध्यर्थं श्री परमेश्वर प्रीत्यर्थम् आचार्य मुखेन अतिरुद्रमहायागमः प्रायश्चित्त मंगल शिवाराधनं कर्म करिष्ये। ओम नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिन्नराजत्वशीपते पथीतां पतये नमो नमो बभ्रुषाय विद्याधिनेन्दानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवत्सहेतीनगतां पतये नमो नमो रुद्रायाजतापिने क्षेत्राणां पतये नमो नमः सूतायाहं च यमनानां पतये नमो नमो रोहिताय स्थपतये कक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वाणिवस्त्रायुधरीणां पतये नमो नमः उच्चैर्घोषाय क्रन्दजदेवक्तीनां पतये नमो नमः कृत्स्नमीताय धावते स्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः कुकुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिणे ईचुधिवते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते अस्तायूनां पतये नमो नमो निचेरमे वरचनायारण्यानां पतये नमो नमः श्रीकाभिभ्यो जिघातं सद्भ्यो विष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्जरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलञ्जानां पतये नमो नमः इषुमद्भ्यो धन्वाभिभ्यष्टवो नमो नमः आतन्मानेभ्यः प्रतिदधानेभ्यष्टवो नमो नमः आयत्सद्भ्यो विसृजद्भ्यष्टवो नमो नमोऽस्यद्भ्यो विद्यद्भ्यष्टवो नमो नमः आसीनेभ्यश्चजानेभ्यष्टवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च ओ नमस्तिष्ठद्भ्यो धावद्भ्यष्टवो नमो नमः सभाभ्यः सभापतिभ्यश्च ओ नमो अश्वेभ्योऽश्वपतिभ्यष्टवो नमः नम आव्याधिनीभ्यो विद्यन्तेभ्यष्टवो नमो नमः उगणाभ्यस्त्रंहतीभ्यष्टवो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यष्टवो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च ओ नमो गणेभ्यो गणपतिभ्यष्टवो नमो नमो विरूपेभ्यो इष्टरूपेभ्यष्टवो नमो नमो महद्भ्याक्षुल्लकेभ्यष्टवो नमो नमो रथेभ्यो रथेभ्यश्च ओ नमो रथेभ्यो रथपतिभ्यष्टवो नमो नमः सेनाभ्यस्तेनादिभ्यश्च ओ नमो नमः क्षत्रभ्यः संग्रहेतृभ्यष्टवो नमो नमस्तक्षभ्यो रथकानेभ्यष्टवो नमो नमः कुलालेभ्यः कर्माणेभ्यश्च ओ नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यष्टवो नमो नमः इषकृद्भ्यो धन्वकृद्भ्यष्टवो नमो नमो गजभ्यष्टनिभ्यष्टवो नमो नमः स्वभ्यष्टपतिभ्यष्टवो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपद्दिने च व्युत्तकेनाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीहिष्टमाय च शुभदे च नमो अश्वस्वाय च वामनाय च नमो बृहते च वृषीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्रियाय च प्रथमाय च नमः आचरेजाजिराय च नमः शीघ्रिजाय च शीभ्याय च नमः ऊर्व्याय च वस्त्याय च नमः श्रोत्याय च वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मध्यमाय च वरद्धाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो
याम्याय रक्षेम्याय नम उरुपर्याय रखल्याय नमश्लोक्याय नावसान्याय तमो वन्याय च कक्ष्याय नमः श्रवाय प्रतिश्रवाय नम आशुषेणाय चासुरथाय नमः शूराय चावभिन्दते नमो वर्मिणे तमरोहिणे नमो विद्विने च कवचिने नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च हनन्याय नमो धिष्णवे तप्रभृशाय नमो दुताय हिराय नमो निषङ्गिणे ते श्रीमते नमस्ते कृष्णे समेतायुधने नमस्वायुधाय च सुधन्वने नमः श्रुत्याय पथ्याय नमः कात्याय दीप्याय नमः सूर्याय सरस्याय नमो नाद्याय वैशन्ताय नमः कूप्याय वाक्याय नमो वर्ष्याय वर्ष्याय नमो मेघ्याय विद्याय नमः ईध्याय तप्याय नमो वात्याय रेष्मियाय नमो वास्तव्याय वास्तवाय नमः सोमाय रुद्राय नमः साम्राय अरुणाय नमः शृङ्गाय पशुपतये नमः उग्राय भीमाय नमो उग्रे वधाय दूरे वधाय नमो हुन्द्रे हरियसे नमो क्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे नमः योगवे नमः शङ्कराय मयस्कराय नमः शिवाय शिवतराय नमस्तीर्थ्याय पूर्ण्याय नमः पार्याय पार्याय नमः प्रतरणाय चोत्तरणाय नमः आदार्याय आद्याय नमः शक्त्याय धेन्याय नमस्य गत्याय प्रबाह्याय नम इरण्याय प्रपथ्याय नमः किकुंशलाय दक्षिणाय नमः कवर्धने पुरस्कृते नमो गोष्ठ्याय गृह्याय नमस्तस्याय गेह्याय नमः काट्याय गह्वरेष्ठाय नमो हृदयाय निवेष्ठाय नमः स्वां सत्याय तदस्याय नमः शुष्याय हरित्याय नमो लोप्याय चोलप्याय नमः ऊर्व्याय सौर्व्याय नमः पर्याय नमः नमो गुरवाणाय हरे च नम आक्षिरते तत्प्रक्षिरते च नमो वक्किरिकेभ्यो देवानागृतजेभ्यो नमो क्षीणकेभ्यो नमो विन्मत्तेभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः ॐ शान्तिः ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति ॐ श्रीसांसदाशरुद्रम् आवाह्यामि ॐ भवः श्रीसांसदाशरुद्रम् आवाह्यामि ॐ सुभः श्रीसांसदाशरुद्रम् आवाह्यामि ॐ भूर्भुवस्वः श्रीसांसदाशरुद्रम् आवाह्यामि आवाहित सांसदाशरुद्राय नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादारविन्दयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयमाचमनीं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमन्यवतोतवे नमः नमस्ते अस्तसन्दने बाहुभ्यादवे नमः यात इषु शिवतमाशिवं बभूवते तनुः शिवाशव्याजातवतजातो रुद्रमया याते रुद्रशिवातरोरघोरापापकाश्री प्रजानस्तनवाशन्तमया गिरिशन्ताभिचाकषीः यामिषुं गिरिशन्तहस्ते पुरुषस्तवे शिवाङ्गिरित्रतां गुरुमाहि पुंसयेत्पुरुषं जगत् शिवे रवचसात्तागिरिशाच्छादरामसि यथा नः सर्वविद्यकरलक्ष्मकं सुमनासते अध्यवोदधिमुक्ता प्रथमो नैव्योऽभिषके अहेयश्च सर्वा अन्नं भजन् सर्वाश्च यादधान्यः असौ यस्ताम्रो अरुण उत बभ्रुष्टमङ्गलः ये ते वाग्ं रुद्राभितो दिक्षुष्टिताः सहस्रशो वैशाखं हेड एव हे असौ योपसप्रतिनीलग्रीवो विलोहितः उतेनं गोपालसन्दरसन्दहार्यः तेनं विश्वाभूतार्दृष्टोर्वयादरः नमो अस्तुनीलग्रीवाय सहस्राख्याय मीढुरे अथो ये अस्य सत्त्वानुहन्तेभ्यो नमः प्रमुञ्चधन्वदत्तोभजोरात्मयोज्यां याश्च ते हस्तैषवःपराता भगवोप अवतत्यतनुत्वं सहस्राक्षरते शुभे विशीर्यसञ्जातां मुखाशिरो न स्मराभवान् नित्यन्थरः कवर्तितो विसन्तो बाणभागम् उत अनेशं तस्येषव आहुरस्त्रिजग्नते याते हेतर्मेषुस्तमहस्ते भूतेतनोः यजास्मान् विश्वतत्त्वलक्ष्मणा परिभुजा नमस्ते अस्त्वायुभाजानातदाविष्णवे उभाभ्यां तैर्वो बाहुभ्यां तमधन्वने परिते धन्वरो हेतस्मान् वर्णाक्तो विश्वरः अथो य ईषुदिस्तवारेऽस्मन्निषेहितं शम्भवे नमः नमस्ते अस्तु भगवन्विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां पतये नमो नमः सस्मिञ्जराय त्रिशीपते पथीनां पतये नमो नमो बभ्रुषाय व्याधिनेन्द्राणां पतये नमो नमो हरिकेशायोपवीतने पुष्टानां पतये नमो नमो भवस्य हेति जगतां पतये नमो नमो रुद्राय त्वाविने क्षेत्राणां पतये नमो नमः सूतायाहन्त्याय वनानां पतये नमो नमो रोहे
लोहिताजस्थपतये वृक्षाकामृतेर्मोर्मोन्द्रणे वाणिजालकक्षाकामृतेर्मोर्मो भवन्तजे वारिवस्तिदायुषधेतामृतेर्मोर्म उच्चैर्घोषाय क्रन्ददेवतीतामृतेर्मोर्म कृष्णवीताधामते सत्त्वनामृतये नमः नमः सहमानाय निव्याधिन आव्याधिनीतामृतेर्मोर्म कृपोभाय निषङ्गिणे स्तेदातामृतेर्मोर्मो निषङ्गिण ईशुधिमते तस्करातामृतेर्मोर्मो वञ्चते परिवञ्चते स्तायूतामृतेर्मोर्मो निचेरवे परिचरायारण्यातामृतेर्मोर्मस्त्रकाविभ्यो यथागुं सभ्यो विष्टतामृतेर्मोर्मो किमभ्यो नक्तन्दरद्भक्तगन्तातामृतेर्मोर्म पुष्णीषणे कृतनारकुञ्चातामृतेर्मोर्म इषुमभ्यो तन्वादिभ्यस्तवोदमोर्म आतन्वानेभ्यः प्रतिदधानेभ्यस्तवोदमोर्म आयच्छद्भ्यो विसृजद्भ्यस्तवोदमोर्मोऽस्यद्भ्यो विद्यद्भ्यस्तवोदमोर्म आसीनेभ्यश्चदानेभ्यश्च ओ नमो नमस्तुभ्यो जाग्रद्भ्यश्च ओ नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च ओ नमो नमस्तभाभ्यः सभापतिभ्यश्च ओ नमो नमः अश्वेभ्योऽष्टपदिभ्यश्च ओ नमः नम आव्याधिनेभ्यो हिन्देभ्यश्च वो नमो नमः उगणाभ्यश्च ब्रह्मणेभ्यश्च वो नमो नमः उच्छेभ्यो गृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो स्वरूपेभ्यश्च वो नमो नमः महद्भ्यः फुल्लकेभ्यश्च वो नमो नमः रथेभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्चेनाभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो तथकारेभ्यश्च वो नमो प्राणेभ्यः कुर्माणेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृभ्यो तन्मकृद्भ्यश्च वो नमो नमः मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्द्रे च व्युप्रकेशाय च नमः सहस्राख्याय च शतधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो मीढुष्टमाय च शुभदे च नमो अह्रस्वाय च वामनाय च नमो बृहते च वृषीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवेचाजनाय च नमः शीघ्रिजाय च शीभ्याय च नमः ऊर्ध्याय च वस्तुञ्जाय च नमः स्रोतस्याय च द्वीभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च गर्भाय च नमो निखध्याय च बुद्धिजाय च नमः स्वोभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः पूर्वपरिज्याय च खल्याय च नमः श्लोक्याय च साध्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुरेणाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिम्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च हरण्याय च नमो धिष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो ऋषङ्गिणे तेषु दिपते च नमस्तेक्ष्णेषु वेदाघुने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः स्तूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च डावट्याय च नमो वर्षाय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रुजाय च नृत्याय च नमो वात्याय च रेश्मिनाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो उग्रेवधाय दूरेवधाय च नमो हन्त्रे च हन्यसे च नमो क्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे च वजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च आद्याय च नमः शिष्प्याय च भयन्याय च नमः सिगत्याय च प्रवाह्याय च नमः ईरण्याय च प्रवथ्याय च नमः किंसलाय च दक्षिणाय च नमः कवर्तने च पुरस्पदये च नमो गोष्ठ्याय च गृह्याय च नमस्तर्प्याय च गेह्याय च नमः काट्याय च कक्वरेष्ठाय च नमो हृदयाय च निवेष्ठ्याय च नमः पागुं सभ्याय च रजस्याय च नमः शुष्क्याय च हृत्याय च नमो लोप्याय च लोप्याय च नमः ऊर्ध्याय च सोम्याय च नमः पर्ण्याय च पर्णहत्याय च नमो भगवानाय च विघ्नते च नमः आखिदते च प्रक्षिदते च नमो किलिकेभ्यो देवानागं हृदयेभ्यो नमो क्षीणकेभ्यो नमो गुणकेभ्यो नमः आनिर्हृतेभ्यो नमः आमीयुकेभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां पशूनाम् अभेर्पारोभो येषां किञ्चनावद याते रुद्रशिवाद्रो शिवा विश्वाहभेषुजी शिवा रुद्रस्य भेषुजी तजारोर्जीवसे इमागुं रुद्राय तपसे कवर्तने क्षरद्वीराय प्रभरामहेवतिं यथा निश्यमसद्विपदे चतुष्पदे विष्णुं पुष्टङ्ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनोपेस्कृतक्षरद्वीराय तपसावधेवते यच्छन्दयोष्टमनुराजिते पिता तदस्यावतमरुद्रप्रणीतौ मानो महान्तपुतमानो अर्भकं मानोक्षन्दपुतमानोक्षितं मानो वधेत्पितरं बोधमातरं प्रजावानस्तरोर्द्ररीरिषः मानस्तोकेतरजयमान आयुषिमानो गोषुमानोश्वेषु रीरिषः
वीरान्मानो रुद्रभावितो वधेरशविष्पन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षरद्वीराय सुन्दरस्मै ते अस्तु रक्षा च तो अति च देव प्रोह्यथा च नश्चन्मयच्छद्विरहाः स्तुहिष्टुलङ्गर्थसंयुवानं मृगन्नभीममुपहत्तुमुग्रं मृडाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निवन्तु सेनाः परिणोद्रस्य हेतुर्वृणक्त्वरित्वेषस्य सम्मतिविहायोः अवस्थिरा भगवद्दस्तनश्वमेत्वस्तोकाय तनजाय वडया मीढुष्टमशिवतमशिवो न स्मरा भव परमे वृक्ष आयुधन्निधाय कृत्यं वसार आचर पिनाकं बिभ्रदागहि विकिरितविलोहितमस्ते सूरः यास्ते सहस्रकं हेतुजोऽन्यमस्मन्निवन्ताः सहस्राजास्नावाकुलोस्तव हेतुजः तासामीशानो भगवत्पराधीनामुखाकृति सहस्राणि सहस्रशोणे रुद्राणि भूम्यां तेषाकं सहस्रयोजने धन्वाग्मति अस्मिन् महच्चरणवे अन्तरिक्षे भवाधि नीलग्रीवा श्रीकण्ठा अश्रुवा अथाक्षमातराः नीलग्रीवा श्रीकण्ठादिवं रुद्रा उपश्रिताः ये वृक्षेषु नीलग्रीवा विलोहिताः ये भूतानादीवयो विशेषाः सक्कवर्तिनः ये अन्नैर्वोध्यन्ति पात्रे रुदोचनाथे ये पथाम्बतिरक्षर ऐलवराजितः ये तीर्थानि प्रदनन्दरकालं दोषज्ञः य एतान्तष्टभूजागं षष्ठदिशो रुद्राविदस्थिरे तेषाकं सहस्रयोजनैर्धन्वार्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये द्विजेषां संवादो ऋषभृष्टेभ्यो दशस्ता ते दशदक्षिणा दशप्रथे ते दशोदे ते दशोद्वास्तेभ्यो नमस्तेनो ऋणयन्तु तेजं विष्णोदस्तरोद्वे स्थितं भोजम्भेर्धामि हर नमः पार्वतीपतये हर हर महादेव ॐ त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नं यो रुद्रो विश्वा भुवना विवेशस्मै रुद्रायवोऽस्तु एते सहस्रमयुतं पाशामृत्यो वृत्यादन्तवे तान् यज्ञस्य पालना सर्वानवैरामहे ऋतवे स्वाहा ऋतवे स्वाहा ॐ नमो भगवते रुद्रालक्ष्मे उच्चम्भे पाहि सदाशिवो ॐ शान्तिः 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 महाभिषेकस्नानं समर्पयामि एवं वस्त्राणि देवसावधाथे निवोरक्षितं नवोरज्ञाः अवादितमृता विश्वारथेमित्रावनाटलेथे वस्त्रयुग्मं समर्पयामि ॐ ब्रह्मविष्णुहे शैलान्वितं ब्रह्मसूत्रकं ज्योपवीतदानेन यदां ददामि ज्योपवीतार्थ्यपुष्पाक्षरां समर्पयामि श्रीखण्डं चन्द्रं दिव्यां गन्धाढ्यं सुरोहरं लेपं सुरश्रेष्ठाधारया ज्ञानवारक गन्धद्वारान्दुरादृशानि तिष्ठाङ्गरीषणीम् ईश्वरीं सर्वभूतानन्तामिहोपेक्ष्यं गन्धान् धारयामि अर्चत प्रार्चित प्रजमेधा सुवर्चित अर्चन्द्रपुस्तका उदवर्णधिष्ठर्चिता अक्षतां समर्पयामि आजनेतपरायोर्वारोहं दुष्पणेः कृदाश्च पुण्डरीकाणिहोत्रस्य गृहाय मे पुष्पाणि समर्पयामि नवपूजां करिष्ये ॐ नवशक्तिपूजां करिष्ये ॐ वामायै नमः ॐ ज्येष्ठायै नमः ॐ रौद्रे नमः ॐ काल्ये नमः ॐ कलभिकलन्ये नमः ॐ बलभिकलन्ये नमः ॐ बलप्रवधन्ये नमः मनोन्मन्ये नमः नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तवजं शुद्धं त्वामद्य परमेश्वर अरण्यामि हव्याशं मूर्त्यावाहयाम्यहम् ॐ भूर्भुवस्वरों सशक्तिसाङ्गसायुधसमाहर सपरिवार सर्वालङ्कारभूषित साम्बसदाशिवमूर्तये नमः ॐ भूर्भुवस्वरों आवाहयामि साम्बसदाशिवमूर्तये नमः आवाहितो भव समस्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवगुण्ठितो भव अमृतीकरणो भव व्याप्तो भव सुप्रसन्नवरदो भव क्षमस्वासान्निध्यं गुरु ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं वामदेवर्षिः पंक्तिश्चन्दः सदाशिवरुद्रो देवता बिभ्रद्दोर्विकुठारं मृगमभजवरो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसिनिलयो व्याघ्रतं पात्रवासाः ध्येयो मुक्तापरागामृतर्सकलिता त्रिप्रभः पञ्चवक्त्रः त्र्यक्षः कोटिरकोटिघटिततोहिनरोच्चिष्करोत्तुङ्गमौलिः लं पृथिव्यात्मनेर्वगन्धमुप्यामि आकाशात्मनेव पुष्पमुप्यामि वायुवात्मनेव धूपमुप्यामि क्षममृतात्मनेव नैवेद्यमुप्यामि संसोमात्मनेव ताम्बूलं समर्पयामि गन्धारं चोपदारी सम्पूज्य सकलाराधनैश्वर्चितमस्तु द्वादशनामपूजां करिष्ये ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनामपूजां समर्पयामि महागणाधीश्वराय नमः
श्रीसमृदाशोत्नामः ध्यानं समर्पयामि आवाहनं समर्पयामि पात्रं समर्पयामि अर्घ्यं समर्पयामि आचमनं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धपुष्पाक्षरां समर्पयामि धूपमाघ्रापयामि ॐ मनस्पतिरसोत्पन्नोऽन्धाद्यो धूपोत्तमः आघ्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि धूरसि धूमधूलं दन्तन्धोर्भुजं विजन्धोर्वापस्थं देवानापुषे ॐ उद्दीप्तुष्पजातवेदोऽघ्नरगर्भवा पशोगश्चमक्षमावः जीवनं दतिशोदिश दीपं दर्शयामि नैवेद्यार्थे ॐ विश्वामित्रऋषिः गायत्री छन्दस्सविता देवता तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ठं मृती भव सत्यं वर्तेन परिषिञ्चामि साम्बसदाशोरुद्रानमः महागणाधीश्वरवानिवेद्यार्थिं नालिकेर्गण्यकदलीफलञ्च दाचगुडन्तमहानिवेद्यनिवेद्यामि तत्सदवस्तु अमृतोपस्महे स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिगृह्यतां मध्ये मध्ये व्रतपानीयं समर्पयामि श्रीसन्मतदाशमूर्तये नमः महागणाधीश्वराय समर्पित नारिकेलखण्डं च कदलीफलं च दादगुडन्तमहानिवेद्यं विसर्जयामि तृप्तिरस्तु इन्द्रेश्वराय नमः बोधाय नमः तृप्तिरस्तु अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तकर्पूरमङ्गलनीराजनेन योगः सद्यो जातं प्रपद्यामि सद्यो जाताय मे नमो नमः भवे भवेनातिभवे वपस्पवां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कृविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतधराय नमो अघोरेभ्यो घोरेभ्यो घोरघोरत्रेभ्यो रक्षां धारयामि ॐ गणानान्त्वा गणपतिं हवामहे कविं कवीनाभुवमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आरशृण्वन्नोदिवस्वीरसादरं श्रीविघ्नेश्वराय नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रगतिरेनस्य जः परः स महेश्वरः सबरिमालयित श्रीसाम्प्रदायगोत्रे नमः श्रीमन्महागणाधीश्वराय नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि सम्मां प्रगतानि च तानि तानि गृह्णन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्मात्मं पापात्मा पापसंवः राशिमां त्वयादेव शरणागतवत्सला प्रदक्षिणनमस्कारादि सर्वोपचारपूजाः समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः
कृत्तिवासरे नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि ॐ सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः भालचन्द्राय नमः महागणपतये नमः गजाननाय नमः महागणपतये नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि ॐ यस्य स्मृत्यादनामोक्त्या पूजादिक्रियादिषु यूनं सम्पूर्णदान्यासत्यो वन्देतमच्युतम् अनेन इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुप्त्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां तभ्यावतरेणश्च यत्स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवायेति समर्पयामि अनेन देवत्रमहाजागमहाप्राश्चितमङ्गलशिवाराधकर्मणा श्रीपरमेश्वरप्रियतां तत्सद्ब्रह्मार्पणमस्तु स्वस्ति श्रद्धां मेधां यशप्रज्ञां विद्यां बुद्धिं श्रियं वरम् आयुष्यं देवारोग्यं देहि मे परमेश्वरा ॐ इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्थामदानिषगं सिषद्विश्वे देवासु उक्तवाचः पृथिवीमातं मामाहिगं सेर्मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासं शुश्रूषेण्याः अमनुष्येभ्यस्तं मा देवा अवन्तु शोभायै वितरोनुवदन्तु ॐ शान्तिः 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 हरिः ॐ